ॐ अथ श्री देवेः कृतं उमास्तोत्रं देवाऊचुः। देवि मे जगतामम्ब शिवलोकनिवासिनी सदाशिवप्रिये दुर्गे त्वां नमामो महेश्वरी। श्रीशक्तिं पावनां शान्तां पुष्टिं परमपावनीं वयं नमामहे भक्त्या महादव्यक्तरूपिणीम्। शिवां शिवकरां शुद्धां स्थूलां सूक्ष्मां परायणाम् अन्तर्विद्यासु विद्याभ्यां सुप्रीतां तं नमामहे। त्वं श्रद्धां त्वं धृतिस्त्वं श्री त्वमेवं सर्वगोचरा। त्वं दिधीति सूर्यगता स्वप्रपञ्चप्रकाशिनी या च ब्रह्माण्डसंस्थाने जगज्जीवेषु या जगत् आप्यायदति ब्रह्मादि तृणान्तं तं नमामहे। गायत्री त्वं वेदमाता त्वं सावित्री सरस्वती त्वं वार्ता सर्वजगतां त्वं त्रयी धर्मरूपिणी। निद्रा त्वं सर्वभूतेषु क्षुधा तृप्ति त्वमेव हि। तृष्णां कान्तिश्च सर्वानन्दकरी सदा। त्वं लक्ष्मीः पुण्यकर्त्रीणां त्वं ज्येष्ठा पापिनां सदा। त्वं शान्तिः सर्वजगतां त्वं धात्री प्राणपोषिणी। त्वमन्तः स्वरूपा भूतानां पञ्चानामपि सारकं। त्वं हि नीतिभृतां नीतिर्व्यवसाय स्वरूपिणीं। गीतिस्त्वं सामवेदस्य ग्रन्थिस्त्वं यजुसांहृतिः। ऋग्वेदस्य तथा मात्रा थर्वणस्य परागतिः। समस्तगीर्वाणगणस्य शक्तिस्तमोमयी धात्रिगुणैकदृश्या। रजः प्रपञ्चात् भवैकरूपा या न श्रुता भव्यकरीस्तुतेः। संसारसागरकरालभवान्दुमुख निस्तारकारितरिणश्च निवीतहीना। अष्टाङ्गयोगपरिपालनकेलिदक्षां विद्यागवासनिरतां प्रणमामि तां वै। नासाशिवक्त्रभुजवक्षसि च धृत्या सुखानि वितनोषि सदैव जन्तो। निद्रेति याति सुवगा जगति भवानः सा नः प्रसीदतु भवस्थितिपालनाय। देवि मे जगतामम्ब शिवलोकनिवासिनी सदाशिवप्रिये दुर्गे त्वां नमामो महेश्वरी। श्रीशक्तिं पावनां शान्तां पुष्टिं परमपावनीं वयं नमामहे भक्त्या महादव्यक्तरूपिणीं। शिवां शिवकरां शुद्धां स्थूलां सूक्ष्मां परायणाम् अन्तर्विद्यासु विद्याभ्यां सुप्रीतां तं नमामहे। त्वं श्रद्धां त्वं धृतिस्त्वं श्री त्वमेवं सर्वगोचरा। त्वं दिधीति सूर्यगता स्वप्रपञ्चप्रकाशिनी या च ब्रह्माण्डसंस्थाने जगज्जीवेषु या जगत् आप्यायदति ब्रह्मादि तृणान्तं तं नमामहे। गायत्री त्वं वेदमाता त्वं सावित्री सरस्वती त्वं वार्ता सर्वजगतां त्वं त्रयी धर्मरूपिणी। निद्रा त्वं सर्वभूतेषु क्षुधा तृप्ति त्वमेव हि। तृष्णां कान्तिश्च सर्वानन्दकरी सदा। त्वं लक्ष्मीः पुण्यकर्त्रीणां त्वं ज्येष्ठा पापिनां सदा। त्वं शान्तिः सर्वजगतां त्वं धात्री प्राणपोषिणी। त्वमन्तः स्वरूपा भूतानां पञ्चानामपि सारकं। त्वं हि नीतिभृतां नीतिर्व्यवसाय स्वरूपिणीं। गीतिस्त्वं सामवेदस्य ग्रन्थिस्त्वं यजुसांहृतिः। ऋग्वेदस्य तथा मात्रा थर्वणस्य परागतिः। समस्तगीर्वाणगणस्य शक्तिस्तमोमयी धात्रिगुणैकदृश्या। रजः प्रपञ्चात् भवैकरूपा या न श्रुता भव्यकरीस्तुतेः। संसारसागरकरालभवान्दुमुख निस्तारकारितरिणश्च निवीतहीना। अष्टाङ्गयोगपरिपालनकेलिदक्षां विद्यागवासनिरतां प्रणमामि तां वै। नासाशिवक्त्रभुजवक्षसि च
धृत्या सुखानि वितनोषि सदैव जन्तु निद्रेति याति सुवगा जगति भवानः सा नः प्रसीदतु भवस्थितिपालनाय देवि मे जगतामम्ब शिवलोकनिवासिनी सदा शिवप्रिये दुर्गे त्वां नमामो महेश्वरी श्रीशक्तिं पावनां शान्तां पुष्टिं परमपावनीं वयं नमामहे भक्त्या महादव्यक्तरूपिणीं शिवां शिवकरां शुद्धां स्थूलां सूक्ष्मां परायणाम् अन्तर्विद्यासु विद्याभ्यां सुप्रीतां त्वां नमामहे त्वं श्रद्धां त्वं धृतिस्त्वं श्री त्वमेवं सर्वगोचरा त्वं दिधीति सूर्यगता स्वप्रपञ्चप्रकाशिनी या च ब्रह्माण्डसंस्थाने जगज्जीवेषु या जगत् आप्यायदति ब्रह्मादि तृणान्तं तं नमामहे गायत्री त्वं वेदमाता त्वं सावित्री सरस्वती त्वं वार्ता सर्वजगतां त्वं त्रयी धर्मरूपिणी निद्रा त्वं सर्वभूतेषु क्षुधा तृप्ति त्वमेव हि तृष्णां कान्तिश्छविस्तुष्टि सर्वानन्दकरी सदा त्वं लक्ष्मीः पुण्यकर्त्रीणां त्वं ज्येष्ठा पापिनां सदा त्वं शान्तिः सर्वजगतां त्वं धात्री प्राणपोषिणी त्वमन्तः स्वरूपा भूतानां पञ्चानामपि सारकं त्वं हि नीतिभृतां नीतिर्व्यवसाय स्वरूपिणीं गीतिस्त्वं सामवेदस्य ग्रन्थिस्त्वं यजुसांहुतिः ऋग्वेदस्य तथा मात्रा थर्वणस्य परागतिः समस्तगीर्वाणगणस्य शक्तिस्तमोमयी धात्रिगुणैकदृश्या रजः प्रपञ्चात् भवैकरूपा या न श्रुता भव्यकरीस्तुतेः संसारसागरकरालभवान्दुमुख निस्तारकारितरिणश्च निवीतहीना अष्टाङ्गयोगपरिपालनकेलिदक्षां विद्यागवासनिरतां प्रणमामतां वै नासाशिवक्त्रभुजवक्षसि मानसे च धृत्या सुखानि वितनोषि सदैव जन्तुः निद्रेति याति सुवगा जगति भवानः सा नः प्रसीदतु भवस्थितिपालनाय देवि मे जगतामम्ब शिवलोकनिवासिनी सदा शिवप्रिये दुर्गे त्वां नमामो महेश्वरी श्रीशक्तिं पावनां शान्तां पुष्टिं परमपावनीं वयं नमामहे भक्त्या महादव्यक्तरूपिणीं शिवां शिवकरां शुद्धां स्थूलां सूक्ष्मां परायणाम् अन्तर्विद्यासु विद्याभ्यां सुप्रीतां त्वां नमामहे त्वं श्रद्धां त्वं धृतिस्त्वं श्री त्वमेवं सर्वगोचरा त्वं दिधीति सूर्यगता स्वप्रपञ्चप्रकाशिनी या च ब्रह्माण्डसंस्थाने जगज्जीवेषु या जगत् आप्यायदति ब्रह्मादि तृणान्तं तं नमामहे गायत्री त्वं वेदमाता त्वं सावित्री सरस्वती त्वं वार्ता सर्वजगतां त्वं त्रयी धर्मरूपिणी निद्रा त्वं सर्वभूतेषु क्षुधा तृप्ति त्वमेव हि तृष्णां कान्तिश्छविस्तुष्टि सर्वानन्दकरी सदा त्वं लक्ष्मीः पुण्यकर्त्रीणां त्वं ज्येष्ठा पापिनां सदा त्वं शान्तिः सर्वजगतां त्वं धात्री प्राणपोषिणी त्वमन्तः स्वरूपा भूतानां पञ्चानामपि सारकं त्वं हि नीतिभृतां नीतिर्व्यवसाय स्वरूपिणीं गीतिस्त्वं सामवेदस्य ग्रन्थिस्त्वं यजुसांहुतिः ऋग्वेदस्य तथा मात्रा थर्वणस्य परागतिः समस्तगीर्वाणगणस्य शक्तिस्तमोमयी धात्रिगुणैकदृश्या रजः प्रपञ्चात् भवैकरूपा या न श्रुता भव्यकरीस्तुतेः संसारसागरकरालभवान्दुमुख निस्तारकारितरिणश्च निवीतहीना अष्टाङ्गयोगपरिपालनकेलिदक्षां विद्यागवासनिरतां प्रणमामतां वै
न साशिवक्त्रभुजवक्षसि मानसे च धृत्या सुखानि वितनोषि सदैव जन्तो निद्रेति याति सुवगा जगति भवानः सा नः प्रसीदतु भवस्थितिपालनाय देवि मे जगतामम्ब शिवलोकनिवासिनी सदाशिवप्रिये दुर्गे त्वां नमामो महेश्वरी श्रीशक्तिं पावनां शान्तां पुष्टिं परमपावनीं वयं नमामहे भक्त्या महादव्यक्तरूपिणीं शिवां शिवकरां शुद्धां स्थूलां सूक्ष्मां परायणाम् अन्तर्विद्यासु विद्याभ्यां सुप्रीतां त्वां नमामहे त्वं श्रद्धां त्वं धृतिस्त्वं श्री त्वमेवं सर्वगोचरा त्वं दिधीति सूर्यगता स्वप्रपञ्चप्रकाशिनी या च ब्रह्माण्डसंस्थाने जगज्जीवेषु या जगत् आप्यायदति ब्रह्मादि तृणान्तं तं नमामहे गायत्री त्वं वेदमाता त्वं सावित्री सरस्वती त्वं वार्ता सर्वजगतां त्वं त्रयी धर्मरूपिणी निद्रा त्वं सर्वभूतेषु क्षुधा तृप्ति त्वमेव हि तृष्णां कान्तिश्च सर्वानन्दकरी सदा त्वं लक्ष्मीः पुण्यकर्त्रीणां त्वं ज्येष्ठा पापिनां सदा त्वं शान्तिः सर्वजगतां त्वं धात्री प्राणपोषिणी त्वमन्तः स्वरूपा भूतानां पञ्चानामपि सारकं त्वं हि नीतिभृतां नीतिर्व्यवसाय स्वरूपिणीं गीतिस्त्वं सामवेदस्य ग्रन्थिस्त्वं यजुसांहुतिः ऋग्वेदस्य तथा मात्रा थर्वणस्य परागतिः समस्तगीर्वाणगणस्य शक्तिस्तमोमयी धात्रिगुणैकदृश्या रजः प्रपञ्चात् भवैकरूपा या न श्रुता भव्यकरीस्तुतेः संसारसागरकरालभवान्दुमुख निस्तारकारितरिणश्च निवीतहीना अष्टाङ्गयोगपरिपालनकेलिदक्षां विद्यागवासनिरतां प्रणमामि तां वै न साशिवक्त्रभुजवक्षसि मानसे च धृत्या सुखानि वितनोषि सदैव जन्तो निद्रेति याति सुवगा जगति भवानः सा नः प्रसीदतु भवस्थितिपालनाय देवि मे जगतामम्ब शिवलोकनिवासिनी सदाशिवप्रिये दुर्गे त्वां नमामो महेश्वरी श्रीशक्तिं पावनां शान्तां पुष्टिं परमपावनीं वयं नमामहे भक्त्या महादव्यक्तरूपिणीं शिवां शिवकरां शुद्धां स्थूलां सूक्ष्मां परायणाम् अन्तर्विद्यासु विद्याभ्यां सुप्रीतां त्वां नमामहे त्वं श्रद्धां त्वं धृतिस्त्वं श्री त्वमेवं सर्वगोचरा त्वं दिधीति सूर्यगता स्वप्रपञ्चप्रकाशिनी या च ब्रह्माण्डसंस्थाने जगज्जीवेषु या जगत् आप्यायदति ब्रह्मादि तृणान्तं तं नमामहे गायत्री त्वं वेदमाता त्वं सावित्री सरस्वती त्वं वार्ता सर्वजगतां त्वं त्रयी धर्मरूपिणी निद्रा त्वं सर्वभूतेषु क्षुधा तृप्ति त्वमेव हि तृष्णां कान्तिश्च सर्वानन्दकरी सदा त्वं लक्ष्मीः पुण्यकर्त्रीणां त्वं ज्येष्ठा पापिनां सदा त्वं शान्तिः सर्वजगतां त्वं धात्री प्राणपोषिणी त्वमन्तः स्वरूपा भूतानां पञ्चानामपि सारकं त्वं हि नीतिभृतां नीतिर्व्यवसाय स्वरूपिणीं गीतिस्त्वं सामवेदस्य ग्रन्थिस्त्वं यजुसांहुतिः ऋग्वेदस्य तथा मात्रा थर्वणस्य परागतिः समस्तगीर्वाणगणस्य शक्तिस्तमोमयी धात्रिगुणैकदृश्या रजः प्रपञ्चात् भवैकरूपा या न श्रुता भव्यकरीस्तुतेः संसारसागरकरालभवान्दुमुख निस्तारकारितरिणश्च निवीतहीना अष्टाङ्गयोगपरिपालनकेलिदक्षां
विद्यागवासनिरतां प्रणमाम तां वै न साक्षिवक्त्रभुजवक्षसि मानसे च धृत्या सुखानि वितनोषि सदैव जन्तु निद्रेति याति सुवगा जगति भवानः सा नः प्रसीदतु भवस्थितिपालनाय इति शिवपुराणे रुद्रसंहितायां पार्वतीखण्डे तृतीयाध्यायान्तर्गतं देवैः कृतं उमास्तोत्रं सम्पूर्णम्।